अविस्मृतिः कृष्णपदारविन्दयोः क्षिणोत्यभद्राणि शमं तनोति च सत्त्वस्य शुद्धिं परमात्मभक्तिं ज्ञानं च विज्ञानविरागयुक्तम् यूयं द्विजाग्र्यावद भूरिभागा यच्चश्वदात्मन्यखिलात्मभूतं नारायणं देवमदेवमीशमजस्रभावा भजदा विवेश्य अहं च संस्मारिदात्मतत्त्वं श्रुतं पुरा मे परमर्षिवक्त्राद् प्रायोपवेशे नृपतेः परीक्षितः सदस्य क्षीणां महतां च शृण्वताम् एतद्वः कथितं विप्राः कथनीयोरुकर्मणः माहात्म्यं वासुदेवस्य सर्वाशुभविनाशनं य एवं श्रावयेन्नित्यं यामक्षणमनन्यधीः श्रद्धावान् योऽनुशृणुयात् पुनात्यात्मानमेव सः।